Hare Krishna, all of you maintain silence, don't talk, don't create disturbance. Hare Krishna. We are learning Lakshmi Narasimha Karavalamba Stotram. We have learned 6 verses from that. Today we will learn from the 7th verse onwards. All of you repeat after me. Samsara, Samsara, Sarpa, Sarpa, Ghana, Ghana, Vaktra, Vaktra, Bhaya, Bhaya, Ugra, Ugra, Tivra, Tivra, Damshtra, Damshtra, Karala, Karala, Visha, Visha, Dagdha, Dagdha, Vinashta, Vinashta, Murtehe, Murtehe, Nagarivahana, Nagarivahana, Sudha, Sudha, Abdhi Nivasa, Abdhi Nivasa, Chaure, Chaure, Lakshmi Narasimha, Lakshmi Narasimha, Mama Dehi, Mama Dehi, Karavalambam. Karavalambam. Translation: O heroic Lord, I am bitten by the terrible serpent of worldly life, which its fierce and frightening mouth and deadly fangs, and my very being is being destroyed by its poison. O Lord, who rides Garuda and dwells in the ocean of nectar, O Lakshmi Narasimha, please save me by holding my hand. Let us learn line by line. Samsara Sarpa. क्यों मेरा आवाज इको हो रहा है? कोई तो दो बार लॉग इन किया है. Please ensure that one of them is muted. Hare Krishna, सुनाई दे रहा है मेरा आवाज? Yes, Prabhu. Yes, Prabhuji. सुनाई दिया, समझ में आ गया? तो प्लीज दो इंस्ट्रूमेंट से अगर लॉग इन किए हैं तो एक को म्यूट कर दो। संसार सर्प घन वक्त्र भयोग्र तीव्र, संसार सर्प घन भयोग्र तीव्र, दंष्ट्रा कराल विषदग्ध विनष्ट मूर्तेः, नागारिवाहन सुधाब्धि निवास सौरे, नागारिवाहन सुधाब्धि निवास शौरे, लक्ष्मी नरसिंहा मम देहि करावलंबम, लक्ष्मी नरसिंहा मम देहि करावलंबम। दो लाइन। संसार सर्प घन वक्त्र भयोग्र तीव्र दंष्ट्रा कराल विषदग्ध विनष्ट मूर्तेः, संसार सर्प घन वक्त्र भयोग्र दंष्ट्रा कराल विषदग्ध विनष्ट मूर्तेः, नागारिवाहन सुधाब्धि निवास सौरे लक्ष्मी नरसिंहा मम देहि करावलंबम, नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नरसिंहा मम देहि करावलंबम। पूरा श्लोक। Samsara Sarpa Ghana Vaktra Bhayogra Tivra. My humble obeisance to the one who is creating disturbance. Please refrain. If you have logged in at two places, mute, or in fact you mute at both the places. You can remain silent and listen. Or if you find difficulty, you can leave the class. Samsara Sarpa Ghana Vaktra Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe. Samsara Sarpa Ghana Vaktra Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe. Nagari Vahana Sudabdhi Nivasha Saure Lakshmi Narasimha Mama Dehi Karavalambam. Nagari Vahana Sudabdhi Nivasha Saure Lakshmi Narasimha Mama Dehi Karavalambam. Pura shlok. Samsara Sarpa Ghana Vaktra Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe Nagari Vahana Sudabdhi Nivasa Shaure Lakshmi Narasimha Mama Dehi Karavalambam. Samsara Sarpa Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe. Nagari Vahana Nivasa Shaure Narasimha Mama Dehi Karavalambam. Let us learn in the tune line by line. Samsara Sarpa Ghana Vaktra Bhayogra Tivra. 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 Damshtra Karala Vishadagdha Vinashta Murtehe. Damshtra Karala Vishadagdha Murtehe. Damshtra Karala Vishadagdha Vinashta Murtehe. Damshtra Karala Vishadagdha Vinashta Murtehe. Nagari Vahana Sudabdhi Nivasha Saure. Nagari Vahana Sudabdhi Nivasa Saure. Nagari Vahana Sudabdhi Nivasa Saure. Nagari Vahana Sudabdhi Nivasa Saure. Lakshmi Narasimha Mama Dehi Karavalambam. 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 Do line. Samsara Sarpa Ghana Vaktra Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe. Samsara Sarpa Ghana Vaktra Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe. Samsara Sarpa Ghana Vaktra Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe. Samsara Sarpa Ghana Vaktra Bhayogra Tivra Damshtra Karala Vishadagdha Vinashta Murtehe. Nagari Vahana Sudabdhi Nivasa Shaure Lakshmi Narasimha मम देहि करावलम्बम्। नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नरसिंह मम देहि करावलम्बम्। पूरा श्लोक। संसार सर्पघन वक्त्र भयोग्र तीव्र दंष्टा कराल विषदग्ध विनष्ट मूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नरसिंह मम देहि करावलम्बम्। संसार सर्पघन वक्त्र भयोग्र तीव्र दंष्टा कराल विषदग्ध विनष्ट मूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नरसिंह मम देहि करावलम्बम्। Verse number 8. संसार दाव दहन भीकर इधर कुछ अलग है, वहां ऊपर कुछ अलग है। आतुर वो शब्द नहीं है यहाँ। आतुर भीकर ऊरु ज्वाला वलीभिः अतिदग्ध तनुरुहस्य त्वत्पाद पद्म सरसी शरण आगतस्य लक्ष्मी नरसिंह मम देहि करावलंबम। Translation: I am caught in the terrible forest fire of worldly life, burned intensely by its fierce and blazing flames, and my whole being is scorched. I have now come seeking refuge in the cool lake of your lotus feet. O Lakshmi Narasimha, please save me by holding my hand. Let us learn line by line. Samsara dava dahana atura bhikara uru. Samsara dava atura bhikara uru. Jwala valibhi. अतिदग्ध तनूरुहस्य त्वत्पादपद्म सरसी शरणागतस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। लक्ष्मी नरसिंहा मम देहि करावलम्बम्। दो लाइन। संसार दावदहन आतुर भीकर ऊरु ज्वालावलिभि अतिदग्ध तनूरुहस्य त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। पूरा श्लोक। संसार दावदहन आतुर भीकर ऊरु ज्वालावलिभि अतिदग्ध तनूरुहस्य त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। नरसिंहा मम देहि करावलम्बम्। लास्ट फोर सब थोड़ा शब्द जोड़कर मैं बोल रहा हूं ताकि it will fit in proper tune. संसार दावदहनातुर भीकरोरु संसार संसार दावदहनातुर भीकरोरु ज्वालावलिभि अतिदग्ध तनूरुहस्य ज्वालावलिभि अतिदग्ध तनूरुहस्य त्वत्पादपद्मसरसी शरणागतस्य त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। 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 दो लाइन। संसार दावदहनातुर भीकरोरु वेट ज्वालावलिभि अतिदग्ध तनूरुहस्य संसार दावदहनातुर भीकरोरु ज्वालावलिभि अतिदग्ध तनूरुहस्य संसार दावदहनातुर भीकरोरु। त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंह मम देहि करावलम्बम्। त्वत्पादपद्मसरसी शरणागतस्य मम देहि करावलम्बम्। त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंह मम देहि करावलम्बम्। त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंह देहि करावलम्बम्। पूरा श्लोक। संसारदावदहनातुरभीकरोरु ਉਹ ਰਹਿ ਰਿਹਾ ਹੈ, ਇਹਦੀ ਮਾਂ ਮੇਰੇ ਤੇ ਬਸਾ ਨਹੀਂ ਖਾਂਦੀ ਇੱਕ ਮਿੰਟ ਵੀ। ਦੁੱਧ ਮੈਂ ਪਤੀਲੇ ਤੋਂ ਆ ਕੇ ਰੱਖਦੇ, ਦੁੱਧ ਗਰਮ ਕਰਕੇ ਰੱਖਦੀ, ਕੁਛ ਨਹੀਂ, ਦਵਾਈ ਦਿੱਤੀ ਹੋਈ ਹੈ ਇਹਨੂੰ, ਡਾਕਟਰ ਕੋਲ ਜਾਣ ਦੀ ਲੋੜ ਨਹੀਂ ਹੈ। जो भी अभी बात कर रहे थे, mute yourself entirely for the class, or if you desire so, you can exit from the class. संसारदावदहन दहनातुरभीकरोरु ज्वालावलिभि अतिदग्धतनूरुहस्य। पूरा श्लोक बोलना है ना? हाँ। Yes, Prabhuji. Yes, Prabhuji. त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंह मम देहि करावलम्बम्। शरणागतस्य लक्ष्मी। पूरा श्लोक। संसारदावदहनातुर भीकरोरु ज्वालावलिभि अतिदग्धतनूरुहस्य त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंह मम देहि करावलम्बम्। मम देहि करावलम्बम्। Verse number 9. संसार जाल पतितस्य जगन्निवास सर्व इंद्रिय अर्थ वदीश अर्थ जश उपमस्य प्रोत्खंडित प्रचुर तालुक मस्तकस्य लक्ष्मी नरसिंह मम देहि करावलम्बम्। Translation. O Lord of the universe, I am trapped in the net of worldly life, like a fish caught by the baited hooks of sense pleasures, and my very self is torn and suffering because of them. O Lakshmi Narasimha, please save me by holding my hand. Let us learn it line by line. Samsara jala patitasya jagannivasa. संसारजालपतितस्य जगन्निवास Sarvendriyartha vadisha. Wait. Sarvendriyartha vadishartha jashopamasya. ProtKhandita prachura taluka mastakasya. Lakshmi Narasimha mama dehi karavalambam. Lakshmi Narasimha मम देहि करावलम्बम्। दो line. संसार जाल पतितस्य जगन्निवास सर्वेन्द्रियार्थ वदिशार्थ जशोपमस्य। प्रोत्खण्डित प्रचुर तालुक मस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। पूरा श्लोक। संसार जाल पतितस्य जगन्निवास सर्वेन्द्रियार्थ वडिशार्थ जशोपमस्य प्रोत्खण्डित प्रचुर तालुक मस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। Let us learn in the tune line by line. Samsara jala patitasya jagannivasa. Samsara jala patitasya jagannivasa. Samsara jala jagannivasa. Sarvendriyartha vadishartha jashopamasya. Sarvendriyartha vadishartha jashopamasya. ProtKhandita prachura talukamastakasya. ProtKhandita prachura talukamastakasya. Lakshmi Narasimha mama dehi karavalambam. Lakshmi Narasimha mama dehi karavalambam. Lakshmi Narasimha mama dehi karavalambam. लक्ष्मी नरसिंहा मम देहि संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य प्रोत्खण्डित प्रचुर तालुक मस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। प्रोत्खण्डित प्रचुर तालुक मस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। प्रोत्खण्डित प्रचुर तालुकमस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। पूरा श्लोक। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य प्रोत्खण्डित प्रचुर तालुकमस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य प्रोत्खण्डित प्रचुर तालुकमस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। One more time. संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य प्रोत्खण्डित प्रचुर तालुकमस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य प्रोत्खण्डित प्रचुर तालुकमस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। I will revise the verses from 7, 8, 9. All of you listen carefully. आज हम 3 श्लोक सीखे, उसका पारायण होगा 7, 8, 9. संसार सर्पघन वक्त्र भयोग्र तीव्र दंष्ट्रा कराल विषदग्ध विनष्ट मूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नरसिंहा मम देहि करावलम्बम्। Verse number 8. संसारदावदहरातुरभीकरूरु ज्वालावलिवि अतिदग्धतनूरुहस्य त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। Verse number 9. संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजशोपमस्य प्रोत्खण्डित प्रचुर तालुकमस्तकस्य लक्ष्मी नरसिंहा मम देहि करावलम्बम्। All of you repeat after me. Hare Krishna, Krishna Krishna, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Hare Rama, Rama Rama, Hare Hare. Hare Rama Hare Rama.